विचारितम्। अद्य रोसुपि इति सूत्रं विचार्यते। यथाक्रमम् अद्य रोसुप् इति सूत्रं व्याख्यायते। रोसुपि इत्यत्र रोः इति एकं पदम्, असुपि इति द्वितीयं पदम्। अस्मिन् सूत्रे गुरुजी विभो इति होता। अस्तु अस्तु, अत्र सः प्रश्नः इदानीं स्मृतः, यो हि भट्टाचार्य महोदयैः उत्थापितः। एतेषां प्रश्नः वर्तते यत् विभोः अवतु, हे विभो अवतु, हे प्रभो अवतु इत्यत्र हरिसर्वेषाम् इति सूत्रं प्रवर्तते न वा इति एतेषां प्रश्नः। हरिसर्वेषाम् इति सूत्रे भो भगो अघो अपूर्वस्य इति पदस्य अनुवृत्तिरायाति। अथ च भो भगो अघो पूर्वस्य योसि इत्यत्र कश्चित् प्रयोगः एवं कल्पनीयः। हे प्रभो अवतु माम्, हे विभो अवतु माम्। अस्मिन् विषये, अस्मिन् प्रयोगे, एतेषु उदाहरणेषु किमिदं भो भगो अघो अपूर्वस्य योसि इति सूत्रं प्रवृत्तिम् अर्हति न वा? अत्र विचारो विधेयः। भो भगो अघो अपूर्वस्य इत्यत्र यो हि द्वन्द्वसमासः प्रदर्शितः, तत्र द्वन्द्वसमासे विभो शब्दः उत प्रभो शब्दः नागतः। तत्र चत्वारः एव शब्दाः भो भोसिति शान्तं निपातं, भगोसिति शान्तं निपातं, अघोसिति शान्तं निपातं, अथ च अ इति चतुर्णां संग्रहणं तत्र कृतं दृश्यते। ततोऽधिकानां शब्दानां तत्र नास्ति संग्रहः। अतः विभोः अवतु माम् इत्यत्र सूत्रमेतत् न प्रवर्तते। यतोहि यद्यपि विभो इत्यत्र भो इति तस्यैव एकदेशः, प्रभो इत्यत्र भो इति तस्यैव एकदेशः, स च नास्ति अर्थवान्, समुदायो हि अर्थवान्, तस्यैकदेशो अनर्थकः। अतः भोसिति शान्तनिपातस्य, भगोसिति शान्तनिपातस्य, अघोसिति शान्तनिपातस्य तत्र ग्रहणं कृतम्। अतः कण्ठतः प्रतिपदोक्तस्य शब्दस्य यद्वा प्रतिपदोक्तानां शब्दानां तत्र ग्रहणं पाणिनिना मुनिना कृतम्। अतः तत्रैव सूत्रमेतत् प्रवृत्तिम् अर्हति, नान्यत्र। अतः अत्र प्रभो अवतु माम्, विभो अवतु माम् इत्यत्र का दशा भविष्यति?
तत्र प्रभो इति सम्बुद्ध्येकवचनान्तं विभो इति सम्बुद्ध्येकवचनान्तं वर्तते। हे विभो अवतु, हे प्रभो अवतु। अत्र किं भविष्यति? तर्हि अत्र स्पष्टं वर्तते, अत्र एङ् ह्रस्वा सम्बुद्धे इत्यनेन सम्बुद्धिलोपः, सम्बुद्धिलोपानन्तरं तत्र ओकारान्तः शब्दः वर्तते। ह्रस्वस्य गुणः इत्यनेन तत्र गुणः भवति। अतः कृत्रिमोऽयम् ओकारान्तः भो शब्दः। वस्तुतः विभु इति उकारान्तः शब्दः वर्तते, प्रभु इति उकारान्तः शब्दः वर्तते। कृत्रिमा कृत्रिमयोः कृत्रिमे कार्य संप्रत्ययः इति न्यायः कश्चित् वर्तते। तदनुसारमपि अत्र विचारणीयम्। अतः सूत्रे तु प्रतिपदोक्तस्य एव ग्रहणं वर्तते, न तु लाक्षणिकस्य। अत्र च लाक्षणिकः प्रयोगः सञ्जातः, लक्षणेन निर्मितः लाक्षणिकः। अतः अत्र सूत्रमेतत् भो भगो अघो अपूर्वस्य इति सूत्रं प्रवृत्तिं नार्हति। लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम्। अतः प्रतिपदोक्तः भोस् इति शान्तनिपातः। अत्र च ह्रस्वस्य गुणः इत्यनेन गुणे कृते, अथ च एङ् ह्रस्वा सम्बुद्धे इत्यनेन एगन्ताद् ह्रस्वान्तात् चाङ्गात् सम्बुद्धे हल् लुप्यते इति रीत्या सम्बुद्धिलोपे कृते सति ओकारान्तं पदान्तम् अत्र पदान्तत्वम् आगतम्। अतः प्रभोवतु विभोवतु अत्र एङः पदान्तादति इत्यनेन सूत्रेण पूर्वरूपः एव क्रियते। अत्र भो भगो अघो पूर्वस्य इति सूत्रस्य प्रवृत्तिरेव न भविष्यति, यतोहि सूत्रमेतत् सकारस्य स्थाने ऋत्वं शास्ति। भो भगो अघो अपूर्वस्य रोर्यादेशः, रोः यादेशः। अत्र ऋत्वमेव नास्ति। सम्बुद्धिनिमित्तकस्य प्रथमैकवचनस्य सम्बुद्धिरूपस्य तु लोपः जातः। अतः विभो प्रभो इत्यत्र सूत्रमेतत् न प्रवृत्तिमर्हति। अतः विभो अवतु मां, प्रभो अवतु माम् इत्यत्र नायं विषयः भो भगो अघो पूर्वस्य योषि इति सूत्रस्य। अत्र तु एङः पदान्तादति इत्यनेन पूर्वरूपे कृते सति हरेव विष्णोव इतिवत् विभोवतु, हे विभो अव, हे प्रभो अव। अत्र पूर्वरूपस्य एव विषयता वर्तते। नापि अत्र सर्वेषां यदि अत्र द्वितीयम् उदाहरणं कल्प्यताम्, यतोहि भट्टाचार्याणाम् अयं प्रश्नः, एते विद्वांसः सन्ति, एते आचार्याः वर्तन्ते आदरणीयाः, एतेषां भवति कश्चित् विशेषः प्रश्नः। अतः एतेषां प्रश्नः यदा विचार्यते, यदि अत्र हे प्रभो गच्छ इत्येवं कश्चित् उदाहरणं, किमपि उदाहरणं, हे विभो गच्छ, हे प्रभो गच्छ इत्येवं रीत्या यदि उदाहरणं प्रदीयते, अत्र च पुनः हलि सर्वेषाम् इत्यनेन सूत्रेण हलि परे भो भगो अघो पूर्वस्य योषि इति सूत्र तु अस्य गतिर्नास्ति।
परन्तु हलि सर्वेषाम् इत्यत्र अस्य सूत्रस्य उदाहरणम् एतद् भवेत् यथा भो लक्ष्मी भो विद्वद्वृन्द भो देवाः इत्यत्र यथा हलि सर्वेषाम् इत्यनेन सूत्रेण यकारस्य लोपः तद्वत् अत्र विभो प्रभो गच्छ विभो रक्ष हे विभो रक्ष हे प्रभो रक्ष इत्येवं रीत्या हलिपरे अत्र विचारः करणीयश्चेत् तर्हि अत्रापि हरि सर्वेषाम् इति सूत्रं न प्रवर्तते यतोहि अत्र सकारत्वमेव नास्ति सकारस्य स्थाने ऋत्वं भवेत् उत तस्य स्थाने यकारादेशः तो यकारः कथं भवेत् पूर्वं यकारः भवेत् अनन्तरं तस्य यकारस्य लोपः हलिलोपः इत्यनेन हलि सर्वेषाम् इत्यनेन सूत्रेण लोपः कर्तुं शक्यते अतः अत्र हे विभो रक्ष मां हे प्रभो रक्ष माम् इत्यत्र विभो प्रभो इत्यत्र यः भो वर्तते तत् अत्र उदाहृत्य प्रदर्शयितुं न शक्यते समुदायो हि अर्थवान् तस्यैकदेशो अनर्थकः लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्य ग्रहणं न तु लाक्षणिकस्य विभो प्रभो इत्यत्र ह्रस्वस्य गुणः इत्यनेन गुणादेशे कृते येन ह्रस्वा सम्बुद्धे इति सोर्लोपे सति अत्र सः सूत्रमेतत् न प्रवर्तते परन्तु अत्र चर्चा करणीया इति एतेषाम् आदेशः आसीत् न आदेशः न भवता तन्त्रयूतम् उक्तम् इतत् इति कारणात् मया विभो इति पदं मया अध्यार्य हाँ सत्यं सत्यं परन्तु इदानीं दुग्धस्य दुग्धं जलस्य जलम् इति रीत्या परिष्कारः जातः दूध का दूध और पानी का पानी हो गया भवान् केवलं तन्त्रयूतम् इति व्याख्यातं भवता तदर्थं मया पृष्टः हाँ सत्यं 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 चर्चा करणीया चर्चायाः अस्ति अवसरः तत्रापि भवादृशाः मूर्धन्याः विद्वांसः अत्र सहयोगं कुर्वन्ति अथ च रुचिं यच्छन्ति अतः अवश्यमेव विचारः कर्तव्यः तत्र भवति कश्चित् महती काचित् महती दृष्टिर्भवति अत्र कश्चित् एवमेव अन्यः अपि प्रश्नः कर्तुं शक्यते परन्तु अत्र एतादृशेषु स्थलेषु सूत्रमेतत् न प्रवर्तते इति अभिप्रायविशेषः आगतः अस्तु यः बारं इंटरनेट व्यवस्था सम्यक् नासीत् तस्मात् कारणात् मध्ये कश्चित् रसोच्छेदः जातः व्याख्यायाः परन्तु अत्र इदानीं सुदिनम् अद्य जातम् अत्र तादृशः कश्चित् विघ्नविशेषः नास्ति अद्य अवश्यमेव नेटवर्क व्यवस्था भविष्यति सावधानेन चेतसा अस्माभिः यत्र रन्तव्यं रमणीयं सूत्रमत्र आयाति रोसुपि इति यथाक्रमं रोसुपि इत्यस्य सन्धिविच्छेदः रः असुपि इत्येवं रीत्या अत्र सन्धिविच्छेदः करणीयः रोसुपि इति सूत्रस्य सन्धिविच्छेदः रः असुपि रः इति एकं पदं षष्ठेकवचनान्तम् असुपि इति द्वितीयं पदं वर्तते रः इति प्रथमैकवचनान्तं पदं वर्तते असुपि इति सप्तम्येकवचनान्तं पदं वर्तते अत्र सूत्रे अहन् इति सूत्रात् अहन् पदस्य अनुवृत्तिर् आयाति अहन् इति नान्तं पदम् अहन् इति सूत्रं वर्तते अग्रे आयास्यति सुबन्त प्रकरणेषु अहन् इति सूत्रम् आयास्यति तस्य सूत्रस्य ततः एव अहन् इति पदम् अस्मिन् सूत्रे आयाति अथ च
अत्र षष्ठ्यन्ततया अहम् इति पदं वस्तुतः लुप्तषष्ठीकं पदं वर्तते। अहम् इति सूत्रे अहम् इति पदं लुप्तषष्ठीकं पदं वर्तते। अतः तत् षष्ठ्यन्तं पदमेव। वस्तुतः अहम् इति पदम् आयाति, परन्तु तत् लुप्तषष्ठीकं वर्तते, अतः षष्ठी विभक्ति अपि अत्र स्मर्यते। अतः वस्तुतः एतत् सूत्रम् एतत् पदम् अह्नः तत्र षष्ठ्यन्तं पदं वर्तते। षष्ठीं च आश्रित्य षष्ठीं च विलोक्य अलोन्त्यस्य इति परिभाषा अत्र प्रवर्तते। अतः अस्य सूत्रस्य अर्थः भवति अह्नः रेफादेशः स्यात् न तु शुपि। अशुपि इत्यत्र नयसमासः, तत्रापि प्रसज्यनयः वर्तते। प्रसज्यनयसमासः अस्ति, न तु पर्युदास नञ्। यतोहि पर्युदास समासः यदि स्वीक्रियते तर्हि पर्युदासः सदृशग्राही। सुप भिन्न सुप सदृश सादृश्यं च प्रत्ययत्वेन। तो अर्थ होता कि अहन के नकार को रेफादेश होता है, प्रत्यय परे रहते हैं, ऐसा अर्थ निकल जाता। यदि अशुप में आप यहाँ परिदाश नहीं मानते तो, अतः प्रत्यय परे रहते होता तो समस्या खड़ी होती। जो प्रयोग बनते हैं वो प्रयोग नहीं बनते, और जो प्रयोग नहीं बनते हैं वो प्रयोग बनने लगते, उदाहरण बनने लगते। अतः यहाँ पर परिदास ने अशुपि इस पद में परिदास ने न मान करके प्रसज्य प्रतिषेध मानना चाहिए। शुभ पर में न हो बस। तो अशुभ पर में हो, कोई भी हो, शुभ भिन्न कुछ भी हो, जो भी है वह पर में मिल जाएगा। तो सूत्र में तत् प्रवर्तते, तत्र सूत्र है जो का सूत्र की प्रवृत्ति हो जाएगी। अर्थ हमारे सामने आ गया, सूत्र भी हमारे सामने आ गया, सूत्र का अर्थ हमारे सामने आ गया। अब इसका उदाहरण यहाँ दिया है ग्रंथकार ने। अहरहः, अहर अहरहः सूत्र में तत् अत्र अहरहः इत्यस्य संधि विच्छेदः यदा क्रियते तर्हि अहन् अहन् इति भवति। अत्र अहन् शब्दस्य नित्य विप्सयो इत्यनेन द्वित्वे कृते सति अहन् अहन् इति असमस्तः असमस्तम् इदं पदं वर्तते। असमस्तः शब्दः अयं वर्तते। अत्र समासस्य कल्पना नास्ति। यदि अहन् अहन् अहः अहः इति समासः भवेत् विप्सायां तर्हि प्रत्यहम् इति शब्दः भवति। यथा दिनं दिनम् इति प्रतिदिनम्, एवमेव अहः अहः इति प्रत्यहम् इति कश्चित् शब्दः समासे भवति। अत्र समासस्य कल्पना न कर्तव्या, अपितु अहन् इत्यस्य नित्य विप्सयो इत्यनेन द्वित्वे कृते सति अहन् अहन् इति कश्चित् स्थितिः काचित् अत्र समुपस्थिता भवति। अस्यां स्थितौ सूत्रमेतत् रोसुप् इति सूत्रं प्रवर्तते। अत्र एतत् सूत्रम् अपवादभूतं सूत्रं वर्तते। वस्तुतः अहन् इति सूत्रस्य अत्र अहन् इति सूत्रमपि प्रवृत्तिम् अर्हति, परन्तु रोरपवादः। अहन् इति सूत्रम् अपि अहन् इत्यस्य नकारस्य ऋत्वं कर्तुम् अत्र आयाति, परन्तु तस्य अपवादभूतम् एतत् सूत्रं वर्तते रोषुपि। सूत्रमेतत् रोषुपि इति सूत्रं रत्वं शास्ति, ऋत्वं न शास्ति, रेफादेशं करोति इति काचित् महती विशेषता। अथवा अत्र रेफादेशमेव साक्षात् शास्ति। अतः अहन् इत्यस्य
अन्नो रेफादेशः स्यात् न तु सुपि। तर्हि अहम् अग्रे अहः, अहम् अग्रे अहः, अस्याम् अवस्थायाम् अहन् इत्यस्य नकारस्य रोसुप् इत्यनेन सूत्रेण अत्र रेफादेशः भवति। असुपि परे, अत्र सुपि परकत्वं नास्ति। अहन् इति शब्दात् अहः इति शब्दः एव परे वर्तते, सुप् परकत्वम् अत्र नास्ति। अतः असुपि परे रोसुप् इत्यनेन सूत्रेण अत्र पूर्वस्य अहन् इति शब्दस्य यो हि नकारः वर्तते तस्य नकारस्य स्थाने रेफादेशः क्रियते। अलोन्त्य परिभाषया षष्ठी निर्दिष्टस्य अलः अन्त्यस्य आदेशः स्यात्। अतः अत्र अहन् इति लुप्त षष्ठीकं पदं वर्तते, अनुवर्तते। अतः अलोन्त्यस्य इति सूत्रसहकारेण अलोन्त्यस्य इति परिभाषया अहन् इत्यस्य नकारस्य अन्तिमः यः नकारः वर्तते तस्य नकारस्य रेफादेशः कृतः। तर्हि अहर् अहः किं जातम्? अहर् अहः अज्जीनं परेण संयोज्यम् अहरहः इति एवं रीत्या अत्र अहरहः इति शब्दस्य सिद्धिर्जाता। एवमेव अहर्गणः, अत्र पश्यन्तु अहर्गणः इत्यत्र समासः वर्तते। अन्नां गणः इति अहर्गणः समूहः इत्यर्थः। यथा शुक्लपक्षः भवति, कृष्णपक्षः भवति, शुक्ले पक्षे 15 दिनानां समूहः। यद्यपि दिनानां समूहः कुत्रापि न भवति, मध्ये रात्रेः व्यवधानात्, वस्तुतः दिनानां समूहः कुत्रापि न भवति मध्ये रात्रेः व्यवधानात्, परन्तु नान्तरीयकतया रात्रिव्यवधानं सोढव्यं वर्तते। अतः यथा नवरात्रम् अत्र नवानां रात्रीणां समाहारः, तद्वत् अत्र अहन्नां गणः, गणः नाम समूहः, दिनों का समूह। अत्र समासानन्तरम् अहन् इति नकारस्य रोसुप् इत्यनेन सूत्रेण अत्र रेफादेशः भवति। अत्रैव जिज्ञास्यते यत् समासानन्तरं सुपो धातु प्रातिपदिकयोः इत्यनेन यो हि प्रातिपदिकावयवभूतं सुप् तस्य लुक् जातं, तस्य अंतर्वर्तिनः विभक्तिम् आश्रित्य अत्र सुविपरकत्वं भविष्यति। सूत्रमेतत् अहर्गणः इत्यत्र कथं प्रवृत्तिम् अर्हति? तर्हि अत्र प्रत्ययलोपे प्रत्ययलक्षणं न भवति, न लुङ्ताङ्गस्य इत्यनेन सूत्रेण निषेधात्। अतः अत्र अहर्गणः इत्यत्र अहन् शब्दात् परे सुविपरकत्वं नास्ति, गण इति शब्दः परे वर्तते। अतः नकारस्य स्थाने रेफादेशे कृते सति जलतुम्बिका न्यायेन रेफस्य ऊर्ध्वगमनम् अहर्गणः इत्येवं रीत्या अत्र प्रयोगस्य संसिद्धिर्विधेया। अस्तु, रोसुप् इति सूत्रस्य अर्थः अस्माभिः ज्ञातः, तस्य उदाहरणे अपि अस्माभिः ज्ञाते। इदानीं प्रत्युदाहरणं प्रस्तूयते। अत्रैव ग्रन्थकारः पृच्छति, पूर्वपक्षं करोति, असुपि इति किम्? अर्थात सुपि परे सति रेफादेशः कथं न भवति? सुपि परे रेफादेशः कथं न भवति इति असुपि इति किम् इति पृच्छति।
अर्थात सुप भिन्न पर में हो, ऐसा क्यों कहते हो? तो कहा सुप परे रहते होने लगेगा, तो हो जाए। तो कहा नहीं, रूप की असिद्धि हो जाएगी, अहोभ्याम रूप नहीं बनेगा। अहन शब्द से जब भ्याम विभक्ति लाते हैं तो अहोभ्याम रूप बनता है। तत्र अहन इति प्रातिपदिकं वर्तते नान्तम, ततः तृतीया द्विवचने भ्याम विभक्तौ सत्याम अहन भ्याम अस्याम अवस्थायां सूत्रमेतत् रोसुपीति सूत्रं न प्रवर्तेत। एतदर्थम् अत्र असुपि ग्रहणं कृतम्। अत्र तु सुपि परकत्वं वर्तते, भ्याम इति सुप प्रत्याहारे समायाति, अतः सुप परकत्वं मिलिष्यति। अस्याम अवस्थायां रोसुपीति सूत्रस्य प्रवृत्तिर्न भवेत्। अत्र रोसुपित्तिनेन रेफादेशो न भवेत्, अपितु अहन् इति सूत्रं वर्तते। अहन् इति पदान्तस्य ऋत्वं विधीयते तेन सूत्रेण। अतः अत्र अहोभ्याम इत्यत्र अहन् भ्याम इत्यस्याम् अवस्थायां नकारस्य ऋत्वादेशे कृते और ऋत्वस्य स्थाने अपूर्वकत्वात्, अतो भो भगो अघो पूर्वस्य योषि इत्यनेन अत्र यह आदेशस्तु प्राप्नोति, यद्यपि असिपरकत्वं वर्तते, परन्तु अत्र हसि च इति सूत्रं वर्तते। इत्यनेन हसि च इत्यनेन सूत्रेण अत्र रोः स्थाने उत्वादेशे कृते सति आद्गुणः इत्यनेन गुणे कृते सति अहोभ्याम इति रूपं सिद्ध्यति। अतः अत्र असुपि ग्रहणम् अस्मिन् सूत्रे क्रियते। तत्र लिखति ग्रंथकारः मूले पंक्तिं लिखति, अत्र अहन्निति ऋत्वम्। अस्तु, सूत्रमेतत् सम्यक् रूपेण अस्माभिः व्याख्यातं। भवद्भिश्च अस्य सूत्रस्य अर्थः, उदाहरणं, प्रत्युदाहरणं च सम्यक् रूपेण परिशीलितम्। इदानीं वार्तिकवचनम् अस्य सूत्रस्य उपरि वार्तिकवचनं समायाति। रूप रात्रि रथंतरेषु ऋत्वं वाच्यम्। अर्थात रोसुपीति सूत्रं वस्तुतः रेफादेशं शास्ति, ऋत्वं न करोति, असुपि परे। परन्तु वार्तिककारः कात्यायन मुनिः अत्र सूत्रकारं वदति यत् भो सूत्रकार, रूप रात्रि रथंतरेषु उत्तरेषु परेषु अहन् इत्यस्य ऋत्वादेशः भवेत्, रेफादेशः न भवेत्। रेफादेशस्य स्थाने ऋत्वादेशः भवेत्। कदा? रूप रात्रि रथंतरेषु उत्तरेषु शब्देषु सत्सु। अर्थात रोसुपि इत्यत्र असुपि ग्रहणं कृतम्। असुपि इत्यस्य सुभिन्नत्वम् अर्थः कृतः। तर्हि रूप रात्रि रथंतर शब्दानामपि सुभिन्नत्वात् एतेषु परेषु रोसुपि इत्यनेन सूत्रेण रेफादेशस्य विधानं प्राप्तं वर्तते। परन्तु कात्यायन मुनिः अत्र पाणिनीयं सूत्रं दृष्ट्वा वार्तिकवचनं करोति यत् अत्र तु ऋत्वं भवेत्। अतः अस्य वार्तिकवचनस्य अर्थः अपि अस्माभिः ज्ञातः। रूप रात्रि रथंतरेषु परेषु अहन् इत्यस्य ऋत्वादेशः भवतु। अस्तु, उदाहरणं पश्यामः। वार्तिकवचनम् अस्माभिः ज्ञातं, वार्तिकवचनस्य अर्थः अस्माभिः ज्ञातः। इदानीम् अस्य उदाहरणं पश्यामः। उदाहरणं वर्तते अहोरूपम्।
कस्यचित् सुंदर्याः रूपं दृष्ट्वा ब्रवीति आश्चर्यचकितः कश्चित् अहो रूपम्। तर्हि अहो रूपम् इत्यत्र अहो इति ओदन्तः निपातः नास्ति वो, एतद् अवश्यमेव ज्ञातव्यम्। अहो रूपम् इत्यत्र अहो इति ओदन्तः निपातः नास्ति, अथ च अत्र पदद्वयम् अपि न कल्पनीयम्। अहम् अग्रे रूपम् इत्येवं वर्तते सन्धिविच्छेदः। अत्र अहन् इत्यस्य नकारस्य रेफादेशः सूत्रेण रोसुपित्यनेन सूत्रेण अत्र रेफादेशः प्राप्नोति। वार्तिकवचनात् अत्र ऋत्वं विधीयते। तस्य ऋत्वस्य च हसि च इत्यनेन सूत्रेण उत्वादेशे कृते आद्गुणः इत्यनेन गुणे कृते अहो रूपम् इति रूपम् अत्र सिद्ध्यति। अहो रूपम्। अत्र यदि एतद् वार्तिकवचनं न स्यात् तर्हि किं भविष्यति? तर्हि रोसुप् इत्यनेन रेफादेशः भविष्यति। रेफादेशे कृते सति रोरि इति सूत्रः आगमिष्यति। रेफे परे एकस्य रेफस्य लोपः, अथ च ढ्रलोपे पूर्वस्य दीर्घगुण इत्यनेन दीर्घस्य कल्पना। अहारूपम्, अहो रूपम् इत्यस्य स्थाने अहारूपम् इति काचित् विपरीता स्थितिः भवितुं नार्हेत्। एतदर्थम् अत्र वार्तिकवचनम् अवश्यमेव आवश्यकं वर्तते। तेन अहो रूपम् इति शब्दस्वरूपस्य सिद्धिर्जाता। अस्तु, द्वितीयं रूपं पश्यामः। गतमहो रात्रिरेषा। गतम् अहः रात्रिः एषा। दिन तो निकल गया। Go away, illness, go away. Illness, go away. Go away, go away, go away. Illness, go away. परमेश जी माइक ऑफ करिए। परमेश जी माइक ऑफ करिए। हाँ ठीक है। तो देखिए, गतम अहो गतम अहः रात्रिरेषा। अब यहां पर देखो, गतम अहो रात्रिरेषा। अत्र रात्रि शब्दे उत्तरे परे अहन् इत्यस्य ऋत्वं शास्ति वार्तिकवचनम् एतत्। ऋत्वे कृते सति हसि च इत्यनेन उत्वे गतमहो रात्रिः एषा, ऐसा संधि विच्छेद होकर के रूप बन जाएगा। संधि बना करके हमने ये रूप बना लिया। तो ये दूसरा उदाहरण भी गतार्थ हो गया। और ऐसे ही यहाँ आगे उदाहरण देते हैं अहोरात्रः। अहन और रात्रि शब्द है, तो रात्रि शब्द परे रहते ही यहाँ पर ऋत्वादेश होता है। यहाँ तो रात्रि शब्द पर में नहीं है, यहाँ तो रात्रः शब्द पर में है। तो यहाँ कैसे ऋत होगा? तब कहा एक देश विकृतस्य अनन्यत्वात्। एका परिभाषा वर्तते, एक देश विकृतमनन्यवत् छिन्नेपि पुच्छे स्वास्वैव नाशो न गर्धवः। इसलिए यहाँ पर क्या होगा? रात्रि शब्द नहीं है, अपितु रात्र शब्द है। अतः यहाँ एक देश विकृत मनन्यवत के अनुसार रात्रि शब्द पर रहते अहन के नकार को रू आदेश होता है। इसकी जगह पर हाँ रात्र शब्द पर में है तो भी यहाँ पर अहन के नकार को
रुत्वादेश हो जाएगा और हसीच से उत् हो जाएगा, तो अहोरात्रः अहोरात्रः इति प्रयोगः संसिद्ध्यति। अत्र समासः वर्तते रात्रान्नाः पुंसि इत्यनेन पुल्लिङ्गत्वं भवति इति समासस्य काचित् प्रक्रिया वर्तते। तत्र समासान्त प्रत्यये सति भसंज्ञायां सत्यां यचि भम इत्यनेन रात्रिपदोत्तरीकारस्य लोपः अपि भवति इति काचित् वर्तते प्रक्रिया। यदा समास प्रकरणम् आगमिष्यति तदा वयं पुनः अस्य स्मरणं कारिष्यामः। इदानीं तु अस्य वार्तिकवचनस्य उदाहरणत्वेन अत्र उत्वस्य एव ऋत्वम् उत्वम् एव अत्र मुख्यतया द्रष्टव्यम्। अस्तु, एवमेव अहोरथन्तरम्, अन्नः रथंतरम, तो यहाँ पर भी अहन शब्द है और रथंतर है, तो यहाँ पर भी अहन के नकार को रुत्वादेश हो जाएगा, रु के स्थान पर उत् हो जाएगा, हसी जैसे गुण हो जाएगा, अहो रथंतरम, यह प्रयोग बन करके तैयार हो जाता है। अब द्वितीय वार्तिक वचन और आ रहा है, अहरादीनाम पत्यादिषु वारेभः। अहरादीनाम पत्यादिषु गणपठितेषु शब्देषु परेषु वा रेफादेशः। अब देखिए यहाँ पर जो है रेफादेश होगा। अहरादीनाम का मतलब है कि अहन शब्द है और भी शब्द हैं, उनमें सब जगह यह रेफादेश करेगा। तो विसर्गापवादः, यहाँ विसर्ग प्राप्त होता है। रेफ को, अहरादियों के रेफ को खर्वसाने और विसर्जनीय सूत्र से रेफ आदेश प्राप्त होता है, तो उसका ये अपवाद है। विसर्ग न करके वहां पर रेफ आदेश हो जाएगा। विसर्ग की प्राप्ति उपो क पौच के द्वारा के द्वारा भी हो सकती है, क्योंकि कवर्ग पवर्ग पर में मिलेगा तो वहां विसर्ग भी प्राप्त रहेगा, तो विसर्ग होगा। खर्वसाने और विसर्जनीय से होने वाला जो विसर्ग है उसका ही अपवाद होता है। जैसे उदाहरण है अहर पति ही, अन्नाम पति ही इति अहर पति ही, उत अन्नः पति ही। अन्न पति कौन है? सूर्य भगवान। दिन के पति कौन है? सूर्य है। तो अहर पति में अहन अग्रे पति आ जाता है, तो यहाँ पर अहन के नकार को रेफादेश होता है, रुत्व नहीं होगा, रेफादेश हो जाएगा, तो अहर पति बन जाएगा। तो यहाँ रेफ को विसर्ग होना चाहिए, खगवशान और विसर्जनीय, तो उस विसर्ग का ये अपवाद है। रेफ को विसर्ग नहीं होने देगा, अहर पति ही यही प्रयोग बनेगा। यह वार्तिक उसी विसर्ग को रोकने के लिए किया गया है। यदि ये वार्तिक वचन नहीं होता तो रेफ को विसर्ग होने से कोई रोक नहीं पाता, और पक्ष में क्योंकि रेफादेश होता है विकल्प से, रेफादेश जब हो जाता है तब तो अहर पति ही, और जब विसर्ग रेफादेश नहीं होगा तो कुप्पो क पौच, विसर्ग को विसर्ग और विसर्गा भाव दशा में उपधमानी पवर्ग पर में है तो वहां उपधमानी भी होगा। इसलिए अहर पति ही, अहपति, अहपति, इस तरह से तीन प्रयोगों की स्थिति को आप अवश्य समझ लेना, वहां तक आपको बुद्धि दौड़ानी है। ऐसे ही अहरादीनाम, आदि से क्या पकड़े तो कहा धूर्पति ही, धुराम पति ही, धुरह पति इति धूर्पति ही। यहाँ सब जगह रोर्बधाया दीर्घ, धूर्पति में धूर शब्द है, उसको इक को दीर्घ हो जाता है तो धूर्पति बनता है। तो यहाँ पर भी अहरादीनाम प्रत्यादिषु वारेपः से रेफादेश हो जाएगा, तो धूर्पति ही। रेफादेश नहीं होगा तो कुप्पो क पौच सूत्र के द्वारा
रेफ के स्थान पर विसर्ग, और विसर्ग को फिर पति में पकार पर में है तो पद्मानी हो जाएगा। इस तरह से धूर्पति ही, धूपति ही और धूपपति ही उपद्मानी बना करके 3 रूप बनेंगे। ऐसे ही गिरपति ही, गिर शब्द है, गिर शब्द से गिरपति ही, गिर में रोर दीर्घ से इको दीर्घ होकर के गिर। अब यहाँ पर रेफ आदेश हो जाएगा। गुरुजी पत्यादि तो है, तो कुछ आदि का कुछ उदाहरण दीजिए, खाली तो हाँ पति पति चल रहा है। हाँ हाँ, पहले अहरादि का उदाहरण दे रहे हैं। अहर आदियों में हाँ हाँ हाँ, ठीक ग्रंथ है में तो पत्यादि तो खाली पति पति चल रहा है, पति छोड़ के और कुछ दीजिए। ठीक है। बिल्कुल सही बात है, पति पति ही चल रहा है। पत्यादि में फिर आदि से क्या पकड़ेंगे? तो अब ये पत्यादि गण पठित शब्दों को देखना पड़ेगा, मैंने वो देखा नहीं है कौन कौन से और पति इत्यादि पर में है, आदि से क्या पकड़ेंगे? पति पतिर पतिर पति ही, नहीं नहीं और भी उदाहरण बन सकते हैं। वो तो अब चूंकि अनंतम अनंता शब्दाः ते शब्दाः अन्वेषणीयाः, अब मैंने उनकी तरफ पत्यादि गणपठित शब्दों को नहीं देखा है। पत्यादि गणपठित शब्दों को देख करके इसका उदाहरण बता पाएंगे। टीकाकारों ने भी ऐसा कोई उदाहरण दिया नहीं। बाल मनोरमा तत्वोदनी को मैंने देखा तो वहां पर तो कोई ऐसा उदाहरण नहीं मिला, पर संस्कृत साहित्य बहुत ही विपुल है, विस्तृत है, तो कहीं न कहीं पत्यादियों में आदि शब्द के ऐसे कई उदाहरण आएंगे तो हमें समझ लेना होगा। वार्तिककार ने वार्तिक वचन बनाया है, पत्यादि गण पठित, पत्यादि गण जरूर होगा, कोई न कोई होगा, मुझे स्मरण नहीं आ रहा, इसलिए मैं नहीं बता पा रहा हूँ। क्योंकि मैंने इस वार्तिक की जो व्याख्याएं हैं उस व्याख्याओं को देखा तो वहां पर भी कोई पत्यादि आदि शब्द से कोई और पति आदि शब्दों को नहीं दिया है, इन्होंने दिखाया नहीं, इसलिए हम कहने में असमर्थ हैं, बता नहीं पा रहे आपको। पर कहीं ऐसा उदाहरण मिलेगा तो जरूर इसी तरह से उसकी गतार्थता